वायुः पित्तं कफश्चेति त्रयो दोषाः समासतः। विकृता अविकृतदेहं घ्नन्ति ते वर्तयन्ति च ते व्यापिनो अपि ऋण्याभ्यो अधो मध्यो ऊर्ध्वसंश्रयाः। वयोः अहोरात्रिभुक्तानां ते अन्तमध्यादिकाक्रमात् तैः भवेत् विषमस्तीक्ष्णो मन्दश्चाग्निसमे कोष्ठक्रूरो मृदुर्मध्यो मध्यः स्यात् तैः समैः अपि शुक्रार्तवस्थैर्जन्मादो विषणेव विशिक्रमैः तेश्च तिस्रः प्रकृतयोः हीनमध्योत्तमाः पृथक् समधातु समस्तासु श्रेष्ठा निन्दा द्विदोषजाः। तत्र रुक्षो लघु शीतः खरः सूक्ष्मश्चलो अनिल पित्तं सह स्नेह तीक्ष्णोष्णं लघु विस्रं सरं द्रवं स्निग्धः शीतो गुरुर्मन्दः श्लक्ष्णो मृत्स्नः स्थिरः कफः संसर्गसन्निपातश्च तद्वित्तिक्षय कोपदः रसा अश्रुकमांसमेदो अस्ति मज्जा शुक्रनिदातव सप्तदुष्याः मलः मूत्रशक्रुं स्वेदादयो अपि च वृत्तिः समानैः सर्वेषां विपरीतैः विपरेयः। रसाः स्वादु अम्ललवण तीक्ष्ण उष्ण कषायकाः षड्द्रव्यम् आश्रितास्ते च यथा पूर्वं बलाववा अद्या मारुतं घ्नन्ति त्रयस्तिक्तादयः कफं कषायतिक्तमधुरः पित्तमन्येतु शमनं कोपनं स्वस्थ-इथं द्रव्यमिति त्रिधा उष्णशीतगुणोत्कर्षात् तत्र वीर्यं द्विधा स्मृतम् त्रिधा विपाको द्रव्यस्य स्वादु अम्लकटुकात् गुरुमन्द हिमस्निग्ध श्लक्ष्णसान्द्र मृदुस्थिराः गुणाः स सूक्ष्मविशदा विंशतिः स विपर्ययाः कालार्थकर्मणा योगो हीनमिथ्या अतिमात्रकाः सम्यक् योगश्च विज्ञेयो रोगारोग्य एककारणम् रोगस्तु दोषवैषम्यं दोषसाम्यम् अरोगता निजागन्तु विभागेन तत्र रोगा द्विधा स्मृताः मनोभेदात् अधिष्ठानम् अपि द्विधा रजस्तमश्च मनसौ दौ च दोषावुधा पृतौ दर्शनस्पर्शनप्रश्नैः परीक्षेत च रोगिणं रोगं निदान प्राग्रूपलक्षणोपशयाप्तिभिः भूमिदेहप्रभेदेन देशमाहुरिह द्विधा जाङ्गल्यं वातभूयिष्ठम् अणुपं तु कपोल्बणं साधारणं समं मलं त्रिधा भूदेशम् आदिशेत् क्षणादिर्व्याधि अवस्था च कालो भेषज शोधनं शमनं च एति समासाद् औषधं द्विधा शरीरजानां दोषाणां क्रमेण परम औषधं बस्तिविर्रेको वमनं तथा तैलं घृतं मधु धीर्य धैर्य आत्मा